ॐ नमो भगवते श्रीधराय श्री श्रीधरप्रार्थस्मरणम् प्रातः स्मरामि गुरुनाथमुखारविन्दं मन्दस्मितं मधुरभाषि विशालभालं भरधरं। परमेकसत्यं वेदान्तबोधमभयं नयनाभिरामम् वेदान्तबोधमभयं नयनाभिरामम् प्राथर्नमामि गुरुदेवमनन्तमाद्यं सद्भक्तवृन्दसुखदं वरदानदक्षम् यन्नामकीर्तनपराजितदुःखदोषं संसारसिन्धुतरणामल पोतपादम् संसार सिन्धुतरणामल पोतपादम् प्रातर्नमामि गुरुनाथपदारविन्दम् गन्धाक्षता पुष्प सुशोभमानम् ब्रह्मादियोगी मुनिवन्द्य सुसेव्यमानम् ध्येयं समस्तजगतां भवमुक्तिहेतु समस्तजगतां भवमुक्तिहेतुम् प्रातर्नमामि वचसा गुरुनामनामा सकलं शमलं निहन्ति वेदान्तवेद्य सुखं सच्चित्सुखं परममङ्गळ दिव्यनाम सुखं परममङ्गल दिव्यनामम् प्राथश्रये श्रुतिनुतां गुरुमात्मतत्वं। मोक्षश्रियं विधृतश्रीधर नामवाच्यं निजमात्मरूपम् त्वं विभातु हृदयेन परं विकाङ्क्षे तत्त्वं विभातु हृदयेन परं विकाङ्क्षे यश्लोकपञ्चकमितं प्रयत पठेद्धि नित्यं प्रभातसमये गुरुमेकभक्त्या ब्रह्मैव शाश्वतमहं न च वस्तु जातं मत्वा न शोचति गुरुम् शरणं प्रपन्नः मन् शोचति गुरुं शरणं प्रपन्नः मन् शोचति गुरुम् शरणं प्रपन्नः